कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झ्रीं झ्रीं छ्रीं छ्रीं द्रां द्रां द्रीं द्रीं द्रव द्रव नमोते भगवते श्रीमते पवित्र जलन सन्ति स्वाहा। तीर्थोत्तम स्नापयामि जन्मतान् जिनान् सर्वादि सिद्धिदान। ओम नृस्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम नृस्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम ऋषि विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। सकलमुनिनाथं तं जिनेन्द्रं सुरेन्द्र समाप्तं स्नापकं स्नापयाम बिन्दुरोकोपनिमण प्रवृत्तिभवातं भोक्ते सर्वमुक्ति लक्ष्मी। ओम ऋषि विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम ऋषि विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम नृस्य विश्वादि वीरान्ताञ्जलि स्मप्यामि स्वाहा। ओम नृस्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम नृस्य विश्वादि वीरान्ताञ्जलि स्मप्यामिति स्वाहा। ओम ह्रं सुगंधित बप्पु विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं श्वेत रहित विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं मलमूत्र रहित विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं हितमित वचन सहित विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं अतुल बल विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं श्वेत रक्त विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं सम चतुर संस्थान विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं वज्रविषमनासनम विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं सुरक्षिता विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं आकाश गमन विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं चतुर्मुख विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं दया दृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं उपसर्ग रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं कबलाहार रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं संपूर्ण कला विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं नख केश वृद्धि रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। अपलक दृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं छाया रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं सर्वभाषा विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं मैत्री भाव विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं दिशा निर्मलता विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं निर्मल आकाश विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं सर्व ऋतु फल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं निर्मल भूमि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं स्वर्ण कमल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं सुगंधित पवन विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं जय ध्वनि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं गंधोदक वृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं कंटक भू रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं पंच आश्चर्य विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं धर्म चक्र विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं अष्ट मंगल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं अशोक वृक्ष विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति स्वाहा। ओम ह्रं सिंहासन विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यामति ओम स्वाहा। ह्रं भामंडल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय। जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम छत्तद विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम चतुष्षष्टि चामर विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम पुष्प वृष्टि विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम दुंधु विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम दिव्य ध्वनि विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम अनंत ज्ञान विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम अनंत बल विशेषण श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम अवधि ज्ञान बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम मन पर जलस्प्यन्ति स्वाहा। ओम नम पदानुसार बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम सभिन्न संसुतत्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम दूरस्वादित्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम दूरस्पर्शत्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम दूरघाणत्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम दूरदर्शित्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम दूरश्रवणत्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम अष्टांग महानिमित्त बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम प्रज्ञा श्रवणत्व बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम प्रत्येक बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम वादित्य बुद्धि श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम अण्म्या विख्या श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम महिमा विख्या श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम लग्म्या विख्या श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम गर्म्या विख्या श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम प्राप्ति विख्या श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। हाँ, उनसे करा दो थोड़ा क्लास। इंद्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम ईश्वत विख्या श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम बसित विख्या श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम प्रतिघात विख्या श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम अंतर्ध्यान विख्या श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम काम रूप विख्या श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम नमस्तलगामित चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम जल चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। जंघा चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। जल्दी जल्दी कहो। ओम हम फल पुष्पत्त चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम अग्नि धूम चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम मेघधारा चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम तंतु चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम ज्योतिष चरण क्रिया श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम हम तपा तप श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम महातपा श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम घोर तपा श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम घोर पराक्रम तपा श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम हम स्वाहा। अघोर ब्रह्मचर्य तपा श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम त्रियुग बल श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। हम आमस श्री मुस्नाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम छलस श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम जल्लौसद श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम मल्लौसद श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम विप्रौसद श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम सर्वौसद श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम मुख निर्विश्रित श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम दृष्टि निर्विश्रित श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम आसी विश्रित श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम दृष्टि विश्रित श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम क्षीर श्राव श्री श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम नम मधुश्राव श्री श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम अमृत श्राव श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति ओम स्वाहा। नम सर्पि श्राव श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम यमक्षिण महान श्री श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम यमक्षिण महालय रिद्धियुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्प्यन्ति स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रव द्रव नमो हति पापं खंडे खंडे जय जय दय दय पच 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 पच। ओम नमो नम झं झिं छिं हं सं झं बं यः सा छां छीं छौ छे छौं छं छ छिं ह्रां ह्रीं ह्रौ ह्रीं ह्रा द्रां द्रीं द्रव द्रव नमोते भगवते श्रीमते टाटा। परम पूज्य भारत में जितने आचार्य मुनि आर्य क्षुल्लक क्षुल्लिका हो समस्त आरोग्यत्व श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्व विघ्न निवार्थम श्री सर्व परमेष्टि परमतर नमः। अस्माकं समस्त शांतिधरकर्ता श्री शांति भट्टारक पाद पद्मप्रसाद सद्धर्म शिवलवृद्धिरस्तु सद्धर्म स्व स्वर्ष स्वर्ग सुदंतु न। ओम विश्वाद्य श्री वर्धमान पद चतुर्वंशति अरहंतु भगवंत सर्वज्ञ परम मंगल नामधेय अस्माकं श्रावक श्रेष्ठी श्री गर्भित जी स्वास्थ्य लाभ शीघ्र स्वास्थ्य लाभ प्राप्त करें। श्री मंगल भावना बातें हैं, विशेष स्वास्थ्य लाभ प्राप्त करें। श्वेतांग जैन की जॉब में प्रमोशन हेतु सची जैन समस्त परिवार से अम्बुज जैन पीयू जैन गौरांश जैन स्वास्थ्य लाभ हेतु बेंगलुरु निवासी समस्त परिवार में सुख शांति समृद्धि श्री मंगल भावना बातें हैं। श्री ज्योति जैन जन्मदिवस की मंगल भावना महावीर प्रसाद जी श्रीमती देवी मनोज जैन गुड़माला जी महेश जैन अलका जैन मनीष जैन शुभम जैन निधि जैन सिद्धार्थ जैन कोमल जैन टोले परिवार सीकर बेंगलुरु निवासी समस्त परिवार से राजीव जी सविता जैन आदित्य जैन सौरभ जैन टीना जैन औजल जैन अग्रम जैन श्वेता जैन इंदौर निवासी समस्त परिवार से श्री नरेंद्र जी नेत्रा जैन आदिश जैन समंत जैन नागपुर निवासी समस्त परिवार से श्री अवनीश जी दसवीं जैन संभव जैन ऋषभ जैन गाजियाबाद निवासी समस्त परिवार से घर में जो भी बाधा हो रही है समस्त निर्विघ्न हो। श्री मंगल भावना समस्त परिवार से समस्त गौरक्षक समस्त रक्षक समस्त विधानकर्ता विजय कुमार जैन उषा जैन आधार जैन जयपुर निवासी समस्त परिवार से यहमित्तम च सिद्धिं तन्वन्तु सद्धर्म कायुषु यहमित्तम च सिद्धिं प्रक्षन्तु नः। ओम नमोते भगवते श्रीमती श्री पारिस्थितंकर श्री रत्नत्य रूपाय दिव्य तेज मूर्ति प्रभाव मंडल मंडिता द्वादश कृषिता अनंत चतुष्टय संहिता समोषण केवल ज्ञान लक्ष्मी शोभिता अष्टादश दोषता षट चतुर्गुण गुण संयुक्ता परमेष्टिपत्र सम्यक ज्ञान स्वयं सिद्धा बुद्ध परमात्मा ने परम सुखा त्रिलोकमयिता अनंत संसार चक्र वर्धना अनंत ज्ञान दर्शन वीर सुख त्रिलोक शंकर सत्य ज्ञान सत्य ब्रह्म परमात्मा ऋषि आर्य श्रावक श्रावक प्रमुख चतुर संगो सब विनाशनय घाती क्रम छयंकराय अजराय अवय अस्माकम समस्त शांतिधरकर्ता श्रावक श्रेष्ठी श्री में प्रमोशन हेतु गर्भित जैन स्वस्थ लाभ हेतु अम्बुज जैन पीहू जैन गौरांश जैन स्वस्थ लाभ हेतु बेंगलुरु निवासी समस्त परिवार में सुख शांति समृद्धि श्री मंगल भावना सची जैन समस्त परिवार से श्री ज्योति जैन की जन्मदिन श्री मंगल महावीर प्रसाद जी श्रीमती देवी मनोज जैन गुड़माला जैन महेश जैन अलका जैन मनीष जैन शुभम जैन निधि जैन सिद्धार्थ जैन कोमल जैन फुलिया परिवार सीकर बेंगलुरु निवासी श्री सची जैन समस्त परिवार से श्री गर्भित जैन के स्वस्थ लाभ हेतु अम्बुज जैन पीहू जैन गौरांश जैन स्वस्थ लाभ हेतु बेंगलुरु निवासी समस्त परिवार से श्वेतांग जी के जॉब में प्रमोशन हेतु समस्त परिवार सुख शांति समृद्धि मंगल भावना श्री राजीव जी सविता जैन आदित्य जैन परिवार से नरेंद्र जैन नेत्रा जैन आदित्य जैन समंत्र जैन नागपुर निवासी समस्त परिवार से अवनीश जी रश्मि जैन संभव जैन ऋषभ जैन गाजियाबाद निवासी समस्त परिवार में सुख शांति समृद्धि मंगल भावना घर में जो भी बाधा हो रही है वह समस्त निर्विघ्न हो। श्री मंगल भावना बातें समस्त परिवार से श्री विजय कुमार जैन उषा जैन आधार जैन जयपुर निवासी समस्त परिवार से व्याधिं गिनन्तो व्याधिं गिनन्तो व्याधिं गिनन्तो श्री जिनाभिषेकम पूजन प्रसाद अस्माकं समस्त शांतिधरकर्ता शिव का नाम सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतो। ओम नमोते भगवती पिक्षीणा शेष दोष कलमसा दिव्य तेज मूर्ति नमा श्री शांतिनाथाय शांति कराय सर्व विघ्न प्रणाशनाय सर्वगत विनाशनाय सर्व समंडल सर्वपदक्षत विनाशनाय सर्वारिष्टि शांति कराय। ओम ह्राम ह्रीं रव नमा मम सर्वज्ञ शांतिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामं छिंचिन रति कामं छिंचिन मिनमिने बलि कामं छिंचिन मिनमिने क्रोधं पापं मरं च छिंचिन मिनमिने अग्निवायुभयं छिंचिन मिनमिने सर्वशत्रुविघ्नं छिंचिन मिनमिने सर्वोपसर्गं छिंचिन मिनमिने सर्वविघ्नभयं छिंचिन मिनमिने सर्वराजभयं छिंचिन मिनमिने सर्वचौरदुष्टभयं छिंचिन मिनमिने सर्वविषादि सिंहादिभयं छिंचिन मिनमिने सर्वग्रहभयं छिंचिन मिनमिने सर्वदोषभयं च छिंचिन मिनमिने सर्वपरमन्त्रं छिंचिन मिनमिने सर्व आत्मघातं परघातं च छिंचिन मिनमिने सर्वसूररोगं कुक्षिरोगं अच्छिरोगं स्वरोगं जयरोगं च छिंचिन मिनमिने सर्वनरमारिं छिंचिन मिनमिने सर्वगजस गोस्मय स्मारं छिंचिन में सर्वशास्त्रधान वृक्ष लता गुल पत्त पुष्प बलमारम छिंचिन में सर्वराष्ट्रमारम छिंचिन में सर्व कुल विरता साकनी डाकनी भयानी छिंचिन में सर्व वेद नियम छिंचिन में सर्व मोह नियम छिंचिन में सर्व पस्मारिम अस्माकं समस्त शांति धाराकर्ता सकल दिगंबर जैन समाज भारतवर्ष समस्त शांति धाराकर्ता सकल जो भी भारतवर्ष में जितने शांतिधार देखते हैं उनके लिए भी मंगल भावना श्री गर्भित जैन के स्वस्थ लाभ हेतु श्वेतांग जैन के जॉब में प्रमोशन हेतु सची जैन अम्बुज जैन पीहू जैन गौरांश जैन स्वस्थ लाभ हेतु बेंगलोर निवासी समस्त परिवार से श्री ज्योति जैन की जन्म के मंगल माही प्रसाद जी श्रीमती देवी मनोज जैन गुड़माला जैन महेश जैन अलका जैन मनीष जैन शुभम जैन निधि जैन सिद्धार्थ जैन कोमल जैन टोले परिवार सीकर बेंगलोर निवासी समस्त परिवार से राजीव जी। सविता जैन, आदित्य जैन, सौरभ जैन, टीना जैन, उज्जवल जैन, अक्रम जैन, श्वेता जैन, इंदौर निवासी समस्त परिवार से नरेंद्र जी, नेत्रा जैन, आदित्य जैन, समंत जैन, नागपुर निवासी समस्त परिवार से समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता समस्त परिवार से विजय कुमार जी, उषा जैन, आधार जैन, जयपुर निवासी समस्त परिवार से अवनीश जी, रश्मि जैन, संभव जैन, ऋषभ जैन, गाजियाबाद निवासी समस्त परिवार से घर में जो भी बाधा हो रही है समस्त निर्विघ्न श्री मंगल भावना समस्त सकल दिगंबर जैन समाज भारतवर्ष समस्त श्रावक श्राविका उपस्थित जनानाम अशुभ कनिंजन दुखानि, अशुभ कनिंजन दुखानि, अशुभ कनिंजन दुखानि, दुष्ट जन कितान मंत्र तंत्र दृष्टि मिष्टि छिद दोषान सर्व दुष्ट देव दानव मिर नर नहर स्वीकृत दोषान सर्वाष्ट कुल नाग जन विस्मयानि सर्व स्थावर संगम सर्वाधिक दोषान सर्व सिंगाष्ट पदाधिक दोषान पर शत्रु देव मोहन वशीकरणादि दोषान ओम अस्मभ्यम चक्र विक्रम सत्य तेज बल सौर we शांति पूरे पूरे सर्व जीवानंदनाम कुरु कुरु सर्व जनानंदनाम सर्व अभ्यनंदनाम कुरु कुरु सर्व गोकुलम च सर्व राजानंदनाम कुरु सर्व ग्राम नगर कीर करपट मतम सम्मानंदनाम सर्वानंदनाम कुरु कुरु स्वाहा। इस सुखम कुलु व्याधि विसन वज्जितम अभ्यंचुरोदय स्वस्तिरस्तु विद्यते श्री शांतिरस्तु शिवमस्तु जयस्तु नित्यमरस्तु। अस्माकं समस्त शांति धारा कर्ता गर्भ जिनके लिए स्वस्थ लाभ हेतु विशेष स्वस्थ लाभ प्राप्त कर श्री मंगल भावना वाते हैं श्री सची जैन, श्वेतांग जैन, जॉब में प्रमोशन हेतु आम्बोज जैन, पीहू जैन, गौरांश जैन स्वस्थ लाभ हेतु बेंगलोर निवासी समस्त परिवार में सुख शांति समृद्धि श्री मंगल भावना समस्त शांति धारा परिवार से समस्त परिवार समस्त श्रावक श्राविका उपस्थित जनानाम तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घरस्तु कुलगोधन सदा संतो सद्धर्म सिमल विद्यरस्तु। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरो शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरो शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरो शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरो शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरो शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरं हरो शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरं शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरं शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं श्याओ सा अनाथ विद्याय रमोरिहंतरं हरो शांतिं कुरु कुरु स्वाहा। आयुर्बल सकल सिद्धनुत्ता सनल्पं धीरं वीरं शरीरं रुच्यते कीर्तिं सिद्धिं वृद्धिं समयतिं प्रतय तरणि स्पैदुच्चे प्रतापं कांतिं शांतिं समाधिं वितरक्तमात्मा शांति धारा संपूजिकानां पितपालिकानां यतीन्द्रिशामन्य तपोधनानां देशष्टे पुरस्य राज्ञ करोतु शांति भगवान जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।